कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या जननी विधात्रिवेद माया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपाल विजया विमला वन्द्या वन्ता वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृता शेष पाषण्डा सदाचारप्रवर्तिका तापत्रयादिसन्तप्तसमाह्लादनचन्द्रिका तरुणी तापसाराध्या चितिस्तत्पललक्षार्थाचिदेकरसरूपिनी चितिस्तत्पल लक्षार्था सन्ततिः परा रूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररसम्पूर्णा जया जालन्धरस्थिता ओड्याणपीठनिलया बिन्दुमण्डलवासिनी रहो रहस्तर्पणतर्पिता सद्यः प्रसाद विश्वसाक्षिणि साक्षिवर्जिता षडङ्गदेवता युक्ता षड्गुण्य नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या रूपा श्रीकण्ठाधशरीरिणि प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ताव्यक्ताव्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयन कुमुदाह्लादकौमुदी भक्ताहार्दतमो भेदभानुमद्भानुसन्ततिः शिवधूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टाशिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचा मगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृति सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सी नित्ययौवना मदशालिनी मरपूर्णित रक्ताक्षी मदपाटल गण्डभूः चन्दन द्रव कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता, तत्पर सेविता कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी मातामलयाचलवासिनी सुमुखीनलिनी सुभृक्षोभना सुरनायिका कालकण्ठी कान्तिमतीक्षोभिणि सूक्ष्मरूपिणि वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना खड्वाङ्गादिप्रहरणा वद नैकसमन्विता पायसान्न प्रिया त्वक्स्ता पशुलोकभयङ्करी अमृतादिमहाशक्तिसंवृदा डाकिनीश्वरी अनाहताब्जनिलया श्यामाभावदनद्वया दंशोज्वलक्ष मालादिधरा रुधिरसंस्थिता कालरात्यादि शक्त्यौघवृता स्निग्धौ धनप्रिया महावीरेन्द्र वरदा राखिण्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रय संयुता वज्रादिकायुधोपेता धामर्यादिभिरावृता रक्तवर्णा मां सनिष्ठा न प्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी स्वादिष्ठालाम्बु जगता चतुर्वक्त्र मनोहरा शूलाध्यायुधसम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता काकिनी काकिनीरूपधारिणी मूला दाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदना सक्तचित्ता साकिन्यम्बा स्वरूपिणी निलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्ति समन्विता हरिद्रानैकरसिका हाकिनीरूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधरा शुक्ष्मसंस्थिता सर्वतोमुखी सर्वौ दनप्रीतचित्ता या किम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलो मजार्चिता बन्धमोचनी बर्बरालका विमर्शरूपिणि विद्यावियदादिजगत्प्रसूः सर्वव्याधिप्रशमनि सर्वमृत्युनिवारिणि अग्रगण्या चिन्त्यरूपा कलिकल्मशनाशिनी कात्यायनी कालहन्त्री कमलाक्षनि सेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षि मोहिनी मुख्या मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्रादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणि माध्वीपानालसामत्ता मातृकावर्णरूपिणी महाकैलासनिलया मृणालमृदु दोर्लता महनीया दया मूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या, विद्या, श्री विद्या, काम श्री विद्या त्रिकूटा कामकोटिका भूतकमला कोटिसेविता शिरस्थिता चन्द्रनिभा बालस्थेन्द्रधनुप्रभा हृदयस्तार विप्रख्या त्रिकोणान्तरदीपिका